सूचिभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वे काम्पन्था मनुष्य धीरा अन्वालेभिरे रथ्यो नरस्मिन्ना जजाग्रतो दूरमुदैति दैवं तदु सुप्तच तथैवैति दूरङ्गमं ज्योतिखान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन जिन्यस्तायते सप्तभूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुहि तस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चित्तकुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिव जन्मनुख्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदधिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिं सर्व